श्रीगुरुभ्यो नमः। गीतासारं शृणुत सदा मनसि विकासं वहत मुदा कामं क्रोधं त्यजत हृदा भूयात् संवित् परसुखदा। गीतासारं शृणुत सदा मनसि विकासं वहत मुदा कामं क्रोधं त्यजत हृदा भूयात् संवित् परसुखदा। विषादयोगात् पार्थेन भणितं किञ्चिन्मोहधिया तं सन्दिग्धं मोचयितुं गीताशास्त्रं गीतमिदं। साङ्ख्यं ज्ञानं जानीहि शरणागतपथमवाप्नुहि। आत्मा नित्या सर्वगतो नैनं किञ्चित् क्लेदयति। फलेषु शक्तिमैव कुरु कार्यं कर्म तु समाचर। कर्माद् बद्धः परमीति कर्मणि सङ्गः पातयति। कर्मणि सङ्गः पातयति। कर्मा कर्म विकर्मत्वं चिन्तय चात्मनि कर्मगतिं। नास्ति ज्ञानसमं लोके त्यज चाहङ्कृतिमिह देहि। त्यज चाहङ्कृतिमिह देहि। वह समबुद्धिं सर्वत्र भव समदर्शि त्वं हि सखे। यो ननुरक्तो न द्विस्ति योगी योगं जानाति। योगी योनं जानाति। मित्रं तव ते शत्रुरपि त्वमेव नान्यो जन्तुरयि। युक्तस्त्वं भव चेष्टासु आहारादिषु विविधासु। आहारादिषु विविधासु। अनात्मरूपामष्टमिधां प्रकृतिमविद्यां ज्ञानीहि। जीवसैव हि परमात्मा यस्मिन् प्रोक्तं सर्वमिदं। यस्मिन् प्रोक्तं सर्वमिदम्। अक्षरपरवरपुरुषन्तं ध्यायन् प्रीतो याति परं। ततस्तमेव ध्यायन् त्वं कालं यापय नश्यन्तं। कालं यापय नश्यन्तं। सर्वं ब्रह्मार्पणबुद्ध्या कर्म क्रियतां समबुद्ध्या। भक्त्या दत्तं पत्रमपि फलमपि तेन स्वीक्रियते। फलमपि तेन स्वीक्रियते। यत्र विभूतिश्रीयुक्ता यत्र विभूतिसत्त्वयुता तत्र तमीशं पश्यन्तं नेष्यद्वेषौ सज्जेति। नेष्यद्वेषौ सज्जेति। कालस्त्यस्य महान् रूपो लोकान् सर्वान् सङ्ग्रसति। भक्त्या भगवद्रूपं तं प्रभवति लोकासन्द्रस्तुं। प्रभवति लोकासन्द्रस्तुं। भक्ति तस्मिन् रतिरूपा शैव हि भक्तोद्धरणचना। भावं तस्य मादाय बुद्धिं तस्मिन् निवेशय। बुद्धिं तस्मिन् निवेशय। क्षेत्रं तज्ज्ञानं जानीहि क्षेत्रे मम तं मा कुरु च। आत्मानं यो जानाति आत्मनि सोऽयं ननु रमते। आत्मनि सोऽयं ननु रमते। सात्विकराजसतामसिका बन्धनहेतव अर्थवर्ज्यः। त्रयं गुणानं योतीतः शैवा ब्रह्म सुखमेति। शैवा ब्रह्मा सुखमेति। चीत्वसंसारिकवृक्षं चीत्वसंसारिकवृक्षं पदं गवेषय मुनिलक्ष्यं तत्किल सर्वं तेजो यत् वेदैः सर्वैः संवेद्यं वेदैः सर्वैः संवेद्यं। सृष्टिर्दैवी च सूरिका द्विविधा प्रोक्ता लोकेऽस्मिन् दैवे सक्ता यान्ति परम् आसुरसक्ता असुरगतिम् आसुरसक्ता असुरगतिं। निश्चयज्ञेदानि च तपसि प्रोक्ता सदिति परा सात् किल सफलं सश्राद्धं तत्किल निष्फलमश्रद्धम्। धर्मान् सर्वान् त्यक्त्यध्वं शरणं व्रज परमात्मानं मोक्षं प्राप्स्यसि सत्यं त्वं सन्तत सच्चिदानन्दघनं सन्तत सच्चिदानन्दघनं। गीतासारं शृणुत सदा मनसि विकासं वहत मुदा कामं क्रोधं त्यजत हृदा भूयात् संवित् परसुखदा। गीतासारं शृणुत सदा मनसि विकासं वहत मुदा कामं क्रोधं त्यजत हृदा भूयात् संवित् परसुखदा। गीतासारं शृणुत सदा गीतासारं शृणुत सदा गीतासारं शृणुत सदा।